हस्त्रनामस्तोत्रम् अस्य श्रीसूर्यसहस्रनामस्तोत्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुपछन्दः सविता देवता सकलाभीष्टसिद्ध्यथे जपे विनियोगः ध्यानम् ध्येयः सदा सवित्रिमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः मकरकुण्डलवान् किरीटी हारीहिरण्मय वपुरधृतशङ्खचक्रः स्तोत्रम् ॐ विश्वविद्विश्वजित्कर्ता विश्वात्मा विश्वतोमुखः विश्वेश्वरो विश्वयोनिर्नियतात्मा जितेन्द्रियः कलाश्रयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर् महात्मा सु महाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वर्ण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राणः पूतात्मा प्रयतः प्रियः नयः सहस्रपातसाधुः दिव्यकुण्डलमण्डितः अव्यङ्गधारी धीरात्मा सविता वायुनन्दनः समाहितमतिर्दाताभिधाता कृतमङ्गलः कपर्दी कल्पपाद्रुद्रः सुमना धर्म समायुक्तो विमुक्तात्मा कृतात्मा कृतिनाम् वरः अविचिन्त्य वपुः श्रेष्ठो महायोगी महेश्वरः कान्तः नियतात्मा निराकुलः कामः कारुणिकः कर्ता कमला कर्मोधनः सब्त महाकरुणिकोत्तमः महा। सञ्जीवनो जीवनाथो जयो जीवो जगत्पतिः अयुक्तो विश्वनिलयः संविभागे वृषध्वजः वृषा कल्पकर्ता कल्पान्तकरणो रविः एक चक्ररथो मौनी सुथो रथि वर तेजोरा सक्रोधनोरश्मालीजो ते राशीर्वेसु दिव्यकृत दिनकृत देवो देवदेवो दिवस्पतिः दीनानाथो हरुहूता दिव्यबाहुर्दिवाकरः यज्ञो यज्ञपतिः पूषा स्वर्णरेताः परावरः परापरज्ञस्तरणिरंशु मनोहरः प्राज्ञः प्राज्ञपतिः सूर्यः सविता विष्णुरंशु मान् सदा गतिर्गन्धवः विहितो विधुराशुगः पतङ्गः पतगः स्थाणुर्विहङ्गो विह गोवरः हरि अश्वो हरिताश्वश्च हरितश्वो जगत् त्रयम्बकः सर्वदमनो भावितात्माभिषग्वरः आलोककृल्लोकनाथो लोकालोक नमस्कृतः कालः कल्पान्तको वहनिस्तपनः सम्प्रतापनः विलोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्र मिहिरो विविधाम्बरभूषणः खगः प्रतर्दनु धन्यो हयगो वाग्विशारदः श्रीमान् शिशिरो वाग्मी श्रीपतिः श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो वसुप्रदः कामचारी महामायो महोग्रो विदितामयः तीर्थक्रियावांसुनयो विभक्तो भक्तवत्सलः कीर्तिः कीर्तिकरो नित्यः कुण्डली कौचीरथि हिरण्यरेताः सप्ताश्वः प्रयतात्मा परं तपः बुद्धिमान् अमरश्रेशो रोचिष्णुः पाकशासनः समुद्रो धन दो धाता मां तमोघ्नो ध्वान्तः वह्निर्होतान्तः कर्णो गुहः पशुमान् प्रयतानन्दो भूतेशः श्रीमताम्बरः नित्योदितो नित्यरथः सुरेशः सुरपूजितः अजितो विजितो जेता जगन्मस्थावरात्मकः जीवानन्दो नित्यकामी विजेता विजयप्रदः पर्जन्योऽग्निस्थितिः स्थेयः स्थाविरोथ निरञ्जाः प्रद्योतनुरथारूढः सर्वलोकप्रकाशकः ध्रुवो मेषी महावीर्यो हंसः संसारतारकः सृष्टिकर्ता क्रिया हेतुर्मार्तण्डो मारुताम् पतिः मरुत्वान्तः न स्त्वष्टा भगो भर्भूर्यमा कपिः वरुणेषो जगन्नाथः कृत्कृत्यः क्रित सुलोचनः विवस्वान् भानुमान् कार्यः कारणस्तेजसान्निधिः असङ्गकामी तिगमांशुर्घर मांशुर्दीप्त दीधितिः सहस्र दीध सहस्त्रांशुर्दिवाकरः गभस्त्रिमान् दीधीति मानः स्रग्वी मणिकुल भास्करः सुरकार्यज्ञः कार्यज्ञः सुरज्येष्ठः सुरपतिः बहुज्ञो वच सम्पतिः तेजोनिधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पतिः ते अहिमानोर्जितो धीमान् अमुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर्धनेशो गणनायकः तीव्रः प्रतापनस्तापि तापनो विश्वतापनः कार्तस्वरो हृषि केशः पद्मनाभो मृताहारः स्थितिमान् केतुमान्नभः अनात्यन्तोच्यतो विश्वो विश्वामित्रो घृणिर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिः श्रेष्ठः शरण्यः सर्वतोमुखः विगाहे वेणुरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः सङ्घरता संयमो यमः णतार्ति हरो वायुः सिद्धकार्यो जनेश्वरः न भो विकाहनः सत्यः सवितात्मा मनोहरः हारि हरि हरो वायु ऋतुः कालानल सुखसेव्यो महातेजा जगताम् एककारणम् महेन्द्रो विष्टुतह स्तोत्रम् स्तुतिहेतुः प्रभाकरः सहस्रकर आयुष्मान् रोगदः सुखदः सुखी व्याधिहा सुखदह सौख्यम् कल्याणं कलताम् वरः आरोग्यकारणम् सिद्धिर् ऋद्धिर् वृद्धिर्बृहस्पतिः हिरण्यरेता आरोग्यम् विद्वान् ब्रध्नो बुधू महान् घर्म कर्ता रुचिप्रदः सर्वप्रियः सर्वसः सर्वशत्रुविनाशनः प्रांशुर्विद्योतनो द्योतः कृति किरणः केयूरीभूषणोद्भासि भासितो भासनो नलः शरण्यातिहरोहूता खद्योतः खगसत्तमः सर्वद्योतो भवद्योतः सर्वद्युतिकरो मतः कल्याणः कल्याणकरः करः कल्यः कल्यकरः कविः कल्याण कृत कल्यवपुः सर्व कल्याण भाजनम् शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशम प्रियः सुनय सुवर्चावर्च सोज्ज्वलः वर्चस्वी सो वर्च वशानुगः तेजस्वी वर्णाध्यक्षो बलिप्रियः यशस्वी तेजोनिलयस्तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगति राशु खगः गोपतिर्ग्रहदेवेशो गोमानेकः प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभः स्वानसुरान्तकः रक्षोघ्नो विघ्नशमनः किरीटी सुमनः प्रियः मरीचिमाली सुमतिः कृताभिक्ष विशेषकः शिष्टाचारः शुभाचारः स्वचाराचार तत्परः मन्दारो माठरो वेणुः क्षुधापः क्ष्मापतिर्गुरुः सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेतः प्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववेदप्रभीतात्मा सर्ववेदलयो महान् वेद मूर्तिश्चतुर्वेदो वेदभृद्वेद पारगः क्रियावानसितो जिश्रुर् व्रतचारी व्रत लोकबन्धुरलङ्कृतः अलङ्कारोऽक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो पूजितः चक्रपाणिर्ध्वजधरः सुरेशो लोकवत्सलः वाग्मिपतिर्महाबाहुः प्रकृतिर्विकृतिर्गुणः अन्धकारापहः श्रेष्ठो युगावर्तो युगादिकृत अप्रमेयः सदा योगी निरहङ्कार ईश्वरः शुभप्रदः शुभः शास्ता शुभ कर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैर्नकारो वृद्धि नलः बलभृद बल दुर्बन्धुर् मतिमान् बलिनाम्बरः अनङ्गो नागराजेन्द्र पद्मयोर्निर्गणेश्वरः संवत्सर ऋतुर्नेता कालचक्र प्रवर्तकः पद्मेक्षणः पद्मयोनिः प्रभावान्नमरः प्रभुः सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः पीतवासाः कृष्णवासा दिग्वासाः त् इन्द्रियातिगः अतिन्द्रियो अनेकरूपः स्कन्दः परपुरञ्जयः शक्तिमाञ्जल दृग्भास्वान् मोक्षहेतुरयो निजः सर्वदर्शी चितादर्शो दुःस्वप्ना शुभनाशनः तरणिर् वेगवान् कष्मलापहः स्पष्टाक्षरो महामन्त्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर्द्युतिरेषो विहङ्गमः महा। विचक्षणो दक्ष इन्द्रः प्रत्यूषः प्रियदर्शनः अखिन्नो वेदनिलयो वेदविद्विदिताशयः वेद प्रभाकरोज्जित रिपुः स्वजनोरुण सारथिः स्कन्दो महितो अभिमतो गुरुः ग्रहराजो ग्रहपतिर्ग्रह नक्षत्रमण्डलः भास्करः सततानन्दो नन्दनो नरवाहनः मङ्गलोऽथ मङ्गलवान् अङ्गल्यो मङ्गलावहः चारुचरितः शीर्णः सर्वव्रतो व्रती चतुर्मुखः पद्ममाली पूतात्मा प्रणतार्तिहा अकिञ्चनः सतामेषो निर्गुणो गुणवांशुचिः सम्पूर्णः पुण्डरीकाक्षो विधेयो योग तत्परः सहस्रांशुः कृतमतिः सर्वज्ञः सुमतिः सुवाक् सुवाहनुमाल्यतामाकृताहारो हरिप्रियः ब्रह्मा प्रचेताः प्रचितः प्रयतात्मा स्थितिरात्मकः शतबिन्दुः शतमुखो गरीयाननलप्रभः धीयो महत्तरो विप्रः पुराण पुरुषोत्तमः विद्या राजाधिराजो हि विद्यावान्भूतिदः स्थितः अनिर्देश्य वपुः श्रीमान् विपाप्मा बहुमङ्गलः स्वहस्थितः स्वः स्थितः सुरथः स्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः स्वर्गः सर्वगः सम्प्रकाशकः दयालुः सूक्ष्मधीः क्षान्तिः क्षेमा क्षेमस्थितिप्रियः भूधरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराहः प्रियकृत् दाता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोऽथ महेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधाशनः विचित्ररथ एकाकी सप्त परापरः सर्वो दधि स्थितिकरः स्थिति स्थेयः स्थिति निष्कलः पुष्कलो विभुः वसुमान् वासवप्रियः पशुमान् वासव स्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवाँस्तत्त्वम् ओङ्कारस्त्रिषु संस्थितः सङ्कल्पयोनिः भगवान् कारणापहः नीलकण्ठोधनाध्यक्षः चतुर्वेद प्रियंवदः वषत्कारोद्गताहूता स्वाहाकारो हूताहुतिः जनार्दनो जनानन्दो नरु नारायणोऽम्बुदः सन्देह नाशनो वायुः धन्वी सुरनमस्कृतः विग्रही विमलो विन्दुः विशोको विमल द्युतिमान् द्योतनो विद्युत् विद्यावान् विदितो बली घर्मदो मदोहासः कृष्णवर्त्मा सुताजितः सावित्री भावितो राजा विश्वामित्रो घृणिर्विराट् सप्तार्चिः सप्त तुर्गः सप्त लोक नमस्कृतः सम्पूर्णोऽथ जगन्नाथः सुमरः प्रियः। सर्वात्मा सर्वकृत सृष्टिः सप्तिमान् सप्तमी प्रियः सुमेधा मेधिको मेध्यो मे धावी मधुसूदनः अङ्गिरः पतिः कालज्ञो धूमिकेतुः सुकेतनः सुखे सुखप्रदः सौख्यः कान्तिः कान्ति प्रियोनिः सन्तापनः सन्तपन आतपस्तप साम्पतिः उमापतिः सहस्रांशुः प्रियकारी प्रियङ्करः प्रीतिर्विमन्युरम्भोत्थः खञ्जनो जगतां पतिः जगत्पिता प्रीतमनाः सर्वः खर्वो गुहोचरः सर्वगो जगदानन्दो जगन्नेतासुरारिः श्रेयः श्रेयस्करो ज्यायान् महानुत्तम उद्भवः उत्तमो मेरुमे मेरु धरणो धरणीधरः ध्यक्षो धर्मराजो धर्मा धर्म प्रवर्तकः रथाध्यक्षो रथगतिः गतिः तरुणस्तूनलः उत्तरोनुत्तरस्तापि अवाक्पतिरपाम्पतिः पुण्यसङ्कीर्तनः पुण्यो हेतुर्लोकत्रयाश्रयः सर्वानुविर्गतानन्दो विशिष्टोत्कृष्ट कर्म कृत व्याधिप्रणाशनः क्षेमः शूरः सर्व जिताम्बरः एकरथो रथाधीशः पिता शनैश्चरस्य हि वैवस्वत गुरुर्मृत्युर्धर्म नित्यो महाव्रतः प्रलम्बहार सञ्चारी प्रद्योतो द्योतितानलः सन्तापहृतपरो मन्त्रो मन्त्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शम्भो मरुतामीश्वरीश्वरः संसारगतिविच्छेत्ता गतिविच्छेत्ता संसारार्णवतारकः सप्त सहस्राचि रत्नगर्भौ पराजितः आत्मा धर्मा धर्मा धर्म धर्मवरप्रदः लोकसाक्षी लोकगुरुः लोकेशचण्डवाहनः धर्मयूपोयूपवृक्षो धनुष्पाणिर्धनुर्धरः पिनागधिमहोत्साहो महामायो महाशनः वीरः शक्तिमतां श्रेष्ठः सर्वशस्त्रभृताम्बरः ज्ञानगम्यो दुराराध्यो लोहिताङ्गो विवर्धनः खगुन्धो धर्मदु नित्यो धर्मकृच्चित्रविक्रमः भगवान् आत्मवान् मन्त्रः चक्षरुणीलोहितः एकोनेकस्त्रयी कालः सविता समितिञ्जयः शारम् भीमः सर्वप्रहरणायुधः सुकर्मा परमेश्वी च नाकपाली दिवि स्थितः वदान्यो आत्रे पराक्रमः द्वापरः परमोदारः परमो ब्रह्मचर्यवान् उदित्य वेषो मुकुटी पद्महस्तो हिमांशुवृत सितः प्रसन्नवदनः पद्मोदर निभानः सायम् दिवा निर्देशो महालयः महारथो महानीशः शेषः सत्व रजस्तमः धृतातपत्र प्रतिमो विमर्शी निर्णयः स्थितः अहिंसकः शुद्धमतिर्द्वितीयो विवर्धनः सर्वदो धनदो मोक्षो विहारी बहुदायकः चारु भगवां नाथो भगवान् सर्वगोव्ययः मनोहर वपुः शुभ्रः शोभनः सुप्रभावनः सुप्रभावः सुप्रतापः सुनेत्रो दिग्विदिक्पतिः राज्ञी प्रियः शब्दकरो ग्रहे शस्तिमिरापः सैधिकेयरिपुर्देवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वर अनादिरूपो दितिजो रत्नकान्तिः प्रभावमयः जगत् प्रदीपो विस्तीर्णो महाविस्तीर्ण मण्डलः एकचक्र स्वर्णरथः स्वर्ण शरीर धृक् निरालम्बो कलनघो धर्म कर्म धर्मात्मा कर्मणाम् साक्षी प्रत्यक्ष परमेश्वरः मेरुसेवी सुमेधावी मेरु, सुमेधा मेरु महान् आधारभूतो रतिमांस्तथा च धन धान्यकृत पापसन्तापहर्ता च मनोवाञ्छितदायकः रोगहर्ता हर्ता राज्यरायी रमणीय गुणो नृडी कालत्रयानन्त रूपो मुनिवृन्द नमस्कृतः सन्ध्या रागकरः सिद्धः सन्ध्यावन्दन वन्दितः साम्राज्यकाननिरतः दुःखक्षय करु भव सागरतारकः भयापहरता भगवान् अप्रमेय पराक्रमः मनुस्वामी मनुपतिर्मान्यो मन्वन्तराधिपः इति श्रीभविष्यपुराणे सप्तमकल्पे श्रीभगवत्सूर्यस्य सहस्रनामस्तोत्रम् सम्पूर्णम्